गुरुतत्त्वविवेचनम् अन्तेनाधिकृतं विश्वं सचक्षस्तुः सचक्षुषं दिदृक्षा च त्वं तु देशिकेन्द्रं सचक्षुषम् अन्धस्य गुरुरेकाक्ष सतस्य द्वयक्षो गुरुर्मतः द्वयक्षाणामपि सर्वेषां गुरुत्रस्यक्षो न तत्समः सहस्राक्षादयः सर्वे द्वयक्षा एव हि केवलं कार्यधये दृश्यो यशमान् त्र्यक्षशिष्यपदे स्थिताः त्र्यक्षस्तु भगवानादिपुरुषः शङ्करो भवः शिष्ट्वा सर्वाणि भूतानि कायमध्येत सन्दिशना उभयातीतममलं तृतीयाक्षस्य गोचरं ददाति प्रार्थितस्तुष्टा श्रीगुरु परमेश्वर स आदिनाथो भगवानादिज्ञानां बुद्धिः स्वात्मर्तिर्महात्मा श्रीदेशिकेन्द्रः करुणाम्बुराशीर्णान् स्वरूपेश्चरति हि लोके क्वचिच् किञ्चित् कुरुते मनस्वी क्वचिन्न किञ्चित् कुरुते प्रमतः बालो यथा क्रीडति सर्वलोके तथैव स क्रीडति पामरेषु स लभ्यते केनचिदेव पुंसा विज्ञायते केनचिदेव पुंसा प्रस्तूयते केनचिदेव पुंसा शिनोति वातं स नरोऽपि धन्यः अन्तेनाधिकृतं विश्वं सचक्षस्तुः सचक्षुषं दिदृक्षा च त्वं तु देशिकेन्द्रं सचक्षुषम् अन्धस्य गुरुरेकाक्ष सतस्य द्वयक्षो गुरुर्मतः द्वयक्षाणामपि सर्वेषां गुरुत्रस्यक्षो न तत्समः सहस्राक्षादयः सर्वे द्वयक्षा एव हि केवलं कार्यधये दृश्यो यशमान् त्र्यक्षशिष्यपदे स्थिताः त्र्यक्षस्तु भगवानादिपुरुषः शङ्करो भवः शिष्ट्वा सर्वाणि भूतानि कायमध्येत सन्दिशना उभयातीतममलं तृतीयाक्षस्य गोचरं ददाति प्रार्थितस्तुष्टा श्रीगुरु परमेश्वर स आदिनाथो भगवानादिज्ञानां बुद्धिः स्वात्मर्तिर्महात्मा श्रीदेशिकेन्द्रः करुणाम्बुराशीर्णान् स्वरूपेश्चरति हि लोके क्वचिच् किञ्चित् कुरुते मनस्वी क्वचिन्न किञ्चित् कुरुते प्रमतः बालो यथा क्रीडति सर्वलोके तथैव स क्रीडति पामरेषु स लभ्यते केनचिदेव पुंसा विज्ञायते केनचिदेव पुंसा प्रस्तूयते केनचिदेव पुंसा शिनोति वातं स नरोऽपि धन्यः इति श्रीकृष्णानन्दयतिविरचितं गुरुतत्त्वविवेचनं सम्पूर्णम्।